ऐक्येन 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 द्वादशानां द्वादशानाम् अशिशिरमहसाम् अशिशिरमहसाम् दर्शयन्ती दर्शयन्ती प्रवृत्तिम् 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 दत्तः दत्तः स्वर्लोकलक्ष्म्याः स्वर्लोकलक्ष्म्याः तिलक तिलक इव इव मुखे मुखे पद्मरागद्रवेण पद्मरागद्रवेण देयात् देयात् दैतेय दर्प क्षति करण रण प्रीणित प्रीणित अम्भोज अम्भोज नाभिः नाभित्वम् उर्व्याः सुरपति विभव स्पर्शि सौदर्शनी वह ऐक्येन द्वादशानामशिशिरमहसाम् दर्शयन्ती प्रवृत्तिम् दत्तः स्वर्लोकलक्ष्म्यास्तिलक इव मुखे पद्मरागद्रवेण देयाद्दैतेयदर्प क्षतिकरणरण प्रीणितां भोजनाभिः नाभिर्नाभित्वमुर्याः नाभिर्नाभित्वमुर्व्याः सुरपति विभवस्पर्शि सौदर्शनीवः ऐक्येन द्वादशानामशिशिरमहसाम् दर्शयन्ती प्रवृत्तिम् ऐक्येन द्वादशानामशिशिरमहसाम् दर्शयन्ती प्रवृत्तिम् दत्तस्वर्लोकलक्ष्म्यास्तिलक इव मुखे पद्मरागद्रवेण
तत्तत्स्वर्लोकलक्ष्म्यास्तिलक इव मुखे पद्मरागद्रवेण दत्तस्वर्लोकलक्ष्म्यास्तिलक इव मुखे पद्मरागद्रवेण देयाद्दैतेयदर्पक्षतिकरणरण प्रीणितां भोजनाभिः देयाद्दैतेयदर्पक्षतिकरणरण प्रीणितां भोजनाभिः देयाद्दैतेयदर्पक्षतिकरणरण प्रीणितां भोजनाभिः नाभिर्नाभित्वमुर्व्याः सुरपतिविभवस्पर्शि सौदर्शनीवः नाभिर्नाभित्वमुर्व्याः सुरपतिविभवस्पर्शि सौदर्शनीवः नाभिर्नाभित्वमुर्याः सुरपतिविभवस्पर्श सौदर्शनीवः ऐक्येन द्वादशानामशिशिरमहसां दर्शयन्ती प्रवृत्तिं दत्तस्वर्लोकलक्ष्म्यास्तिलकैव मुखे पद्मरागद्रवेण देयाद्दैतेयदर्पक्षतिकरणरण प्रीणितां भोजनाभिः नाभिर्नाभित्वमुर्व्याः सुरपतिविभवस्पर्शि सौदर्शनीवः